श्रीगुरुभ्यो नमः। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्। कश्चित् देवदत्तः अत्यन्तं स्थूलो वर्तते, किन्तु सः दिवाकाले कदापि भोजनमेव न करोति। पीनः वर्तते, किन्तु दिवाकाले भोजनं नास्ति। वैद्यः उक्तवान् तस्य कोऽपि रोगोऽपि नास्ति। रोगः अस्ति इति कृत्वा स्थौल्यमस्ति इति न। सः अत्यन्तम् अरोगः वर्तते, आरोग्यं तस्य वर्तते, पीनश्च वर्तते। तर्हि दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम् अस्माभिः ज्ञायते, अंशद्वयं ज्ञायते। सः दिवा भोजनं न करोति, अयम् अंशः प्रमाणेनैव गृहीतः। अस्माकं तत्र कापि भ्रान्तिर्नास्ति। तेन सहैव वयं भवामः चेदपि, दिवाकाले तेन सहैव भवामः, सः किञ्चिदपि न खादति, भोजनं नैव करोति। पीनस्तु दृश्यते एव प्रत्यक्षादिप्रमाणेन। तर्हि दिवा अभुञ्जानस्य पीनत्वं युज्यते वा? इदम् अनुपपन्नं खलु। पीनत्वस्य कारणमेव नास्ति, किन्तु सः पीनः इति वक्तुं शक्यते वा? भोजनं न करोति, तथापि स्थूलः, तस्य रोगोऽपि नास्ति, जेनेटिक् डिसार्डर् अपि नास्ति। तस्य गृहे सर्वेपि स्थूलाः इति कृत्वा अयं स्थूलः इति न। तस्य गृहे सर्वेपि कृशाः एव, तस्य कोऽपि रोगो नास्ति। सः दिवाकाले भोजनम् अपि न करोति। तादृशस्य देवदत्तस्य पीनत्वं युज्यते वा? उपपन्नं भवति वा? न भवति, अनुपपन्नम्। अभुञ्जानस्य, दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम् अनुपपन्नं वर्तते। सम्यक् अवगम्यते खलु? अन्यदेकम् उदाहरणं वदामि। स्वर्गकामो यजेत इति विधिर्वर्तते। अस्य विधिवाक्यस्य कः अर्थः इति ज्ञायते वा? स्वर्गकामो यजेत इति वाक्यस्य कः अर्थः? यः स्वर्गम् इच्छति सः यागं कुर्यात् इति भवन्तः सामान्यतः अर्थं वदन्ति। मीमांसकानां सविधे अयं प्रश्नः क्रियते चेत् यजेत स्वर्गकामः इति वाक्यस्य कोऽर्थः इति शुद्धमीमांसकानां प्रश्नः क्रियते चेत् ते वदन्ति यागः स्वर्गसाधनम् इति वाक्यस्य अर्थः। यजेत स्वर्गकामः इति वाक्यस्य कोऽर्थः? यागः स्वर्गसाधनम्। सम्यक्। यागः स्वर्गस्य साधनम्, यागः स्वर्गस्य कारणम्। स्वर्गः कार्यं, यागः कारणम्। स्वर्गः फलं, यागः कारणम्। सम्यक्। दण्डः घटस्य कारणम् इतिवत् कार्यकारणभावः स्वर्गयागयोर्वर्तते। यागः स्वर्गस्य कारणम्। यागो नाम कः? यागः इति पदं बहुधा श्रुतं खलु। यागः दृष्टो वा? यागः दृष्टः वा?
दृष्टः। यागः दृष्टः अस्ति वा भवद्भिः? होमः दृष्टः, यागः न दृष्टः वा? को भेदः? होमयागयोः कः भेदः? यागः बृहद्रूपेण भवति, होमः लघुरूपेण भवति। होमादेव यागः उत्पद्यते। यागस्य अंगभूतः होमः। यागः धर्मात्मकः, होमः अधर्मात्मको वा? किं भाति? अहमेकं समीचीनं भेदं वदामि वा? यजेत इत्यत्र धात्वर्थः यागः, जुहोति इत्यत्र धात्वर्थः होमः। भवन्तः यादृशं भेदं वदन्ति तादृशः अयमपि भेदः एकः। यागः बृहन् भवति, होमः लघु भवति। यागः धर्मः, होमस्तु तद्वदेव। कश्चित् भेदो वक्तव्यः चेत् अहमपि वक्तुं शक्नोमि। यागः यज धात्वर्थः, होमः ऊ धात्वर्थः। एतादृशं भेदमुक्त्वा प्रयोजनमस्ति वा? किञ्च यागः बृहद् भवति इति केन उक्तम्? बृहद् भवति इत्युक्ते किम्? आकारः, होमकुण्डस्य आकारः महान् भवति वा? किं बृहद् इत्युक्ते? बृहद् भवति इत्युक्ते किम्? बहुदिनानि चलति। होमस्तु 5 मिनिट्स् मध्ये समापयितुं शक्यते। तथा नास्ति। किञ्च यागो वा होमो वा द्रष्टुमेव न शक्यते भोः। द्रष्टुं शक्यते वा? द्रष्टुं न शक्यते। यागादिः धर्मः खलु। धर्मः द्रष्टुं शक्यते वा? धर्मः अतीन्द्रियः खलु। वेदान्तिनां मते इति न, सर्वेषां दार्शनिकानां मते अतीन्द्रियः एव धर्मः। सत्यं न वा? तर्हि कथं द्रष्टुं शक्यते? होमो वा यागो वा, होमः अपि धर्मः। धर्मः इत्युक्ते वेदविहितं किं? वेदविहितः प्रयोजनवदर्थो धर्मः। तर्हि होमोऽपि तादृशः, यागोऽपि तादृशः। तर्हि यदि सः धर्मः, धर्मश्च अतीन्द्रियः, तर्हि द्रष्टुं न शक्यते। तर्हि भवन्तः क्व गत्वा अलौकिकं चक्षुः प्राप्य होमं वा यागं वा दृष्टवन्तः? द्रष्टुं न शक्यते भोः। हविस्त्यागः द्रष्टुं शक्यते इति वा? पश्यन्तु, यागः कः? पारिभाषिकं पदम्। अस्माभिः यद्यद् दृश्यते तत्सर्वं यागो न। यागः इत्युक्ते देवतोद्देशेन द्रव्यत्यागः। सम्यक्? यागः इति क्रियाद्वयम्। देवतोद्देशनं द्रव्यत्यागश्चेति क्रियाद्वयम् अस्ति। किं नाम देवतोद्देशनम् इत्युक्ते देवतावाचकं यत् पदं वर्तते तस्य चतुर्थ्यन्तस्य उच्चारणम्। अग्नये, वायवे, प्रजापतये इति अस्ति खलु। इदम् उच्चारणं देवतोद्देशनं। देवताम् उद्दिश्य द्रव्यत्यागः क्रियते इति उच्यते खलु। तत्र देवतोद्देशनं नाम किम्? देवतावाचकस्य पदस्य चतुर्थ्यन्तस्य उच्चारणम्। इदं देवतोद्देशनम्। सम्यक्? एका क्रिया अवगता। द्वितीया क्रिया द्रव्यत्यागः। द्रव्यत्यागः
न हविषः प्रक्षेपः। अस्माभिः दृश्यते खलु हविषः अग्नौ, संस्कृते अग्नौ हविषः प्रक्षेपः दृश्यते खलु, सः द्रव्यत्यागः न। द्रव्यत्यागः इति मानसी क्रिया। द्रव्यत्यागः शारीरकक्रिया न, शरीरस्य क्रिया नास्ति, मानसी क्रिया। इदं न मम इत्याकारकवृत्तिसम्पादनं द्रव्यत्यागः। अवगम्यते वा? देवतोद्देशनं नाम अग्नये इति उच्चार्य अनन्तरं हविषः प्रक्षेपः क्रियते खलु, तत्काले अस्माकं तादृशी भावना भवेत्, इदं न मम इति। केवलम् उच्चारणं न, इदं न मम इति उच्चार्यते, अनन्तरं मनसि दुःखम् अनुभूयते चेत् सः यागो न। एतावद् घृतं मया अत्र स्थापितं खलु, तद् घृतं मया भुज्यते स्म चेत् कियत् एनर्जी प्राप्तुं शक्यते स्म इति मनसि चिन्त्यते। मुखेन इदं न मम इति उच्यते चेत् यागो न। सम्यक् वा? यागः कः? देवतोद्देशेन द्रव्यत्यागः, क्रियाद्वयम्। अवगम्यते? यागत्वं पर्याप्तिसम्बन्धेन उभयत्र वर्तते। अवगम्यते? क्रियाद्वयं देवता द्रव्यत्यागः इति अपरा क्रिया। एतत् क्रियाद्वयं मिलित्वा यागः। इदानीं वदन्तु, बृहन् वा लघु वा? एतादृशः यागः बृहन् वर्तते वा लघु वर्तते वा? सम्बन्धो नास्ति। यागक्रिया यदि एतादृशी देवतोद्देशेन द्रव्यत्यागरूपा क्रिया एव यागः इति उच्यते चेत् अवगतं? होमः कः तर्हि? संस्कृते अग्नौ हविषः प्रक्षेपः होमः। अग्नौ इति न, अग्नौ किञ्चित् किञ्चित् स्थाप्यते। बहु शैत्यमस्ति, एकं कुण्डं स्वीकृत्य तत्र यत्किमपि वेस्ट् पेपर् स्वीकृत्य वह्निं ज्वालयित्वा पार्श्वे एवम् उपविश्य किमपि किमपि स्थाप्यते, सः होमः न। संस्कृते अग्नौ, आदौ अग्नेः संस्कारः अपेक्षितः। संस्कृते अग्नौ हविषः प्रक्षेपः, इदं सर्वं विधिम् अनुसृत्य कर्तव्यं, तदानीं सः होमो वा यागो वा निष्पद्यते। अस्मिन् काले किं जातमस्ति? शैत्यनिवारणार्थमपि यागः क्रियते, सः यागाभासः। तस्य भगवता श्रीकृष्णेन एकं नाम कृतमस्ति, जानन्ति वा? गीतायामस्ति, यजन्ते नामयज्ञैस्ते दम्भेन अविधिपूर्वकम् इति। सा नाम्ना यज्ञः, न यज्ञः। नामयज्ञः इत्युक्ते नाम्ना एव यज्ञः, वस्तुतः यज्ञो न, नामैव तस्य केवलं यज्ञः इति, सः यज्ञो न। यतोहि अविधिपूर्वकं क्रियते। सम्यक् शास्त्रं प्रमाणीकृत्य खलु कर्तव्यमासीत्, तथा न। यत्किमपि यत् न विहितं तदपि क्रियते, अनन्तरम् अयं मया यागः कृतः इति उच्यते। यागः न सः, नामयज्ञः। सम्यक् अवगतं? तर्हि शास्त्रीयरूपेण वक्तव्यं चेत् यागः कः? देवतोद्देशेन द्रव्यत्यागः। होमः कः? संस्कृते अग्नौ हविषः प्रक्षेपः। तर्हि यागो वा होमो वा धर्मः, विहितक्रिया, द्रष्टुं शक्यते वा? भोः, हविषः प्रक्षेपः द्रष्टुं शक्यते खलु? अस्तु, दधि द्रष्टुं शक्यते वा? किन्तु दधि धर्मः, दधि धर्मः खलु। दध्ना जुहोति इति विधिरस्ति, होमोद्देशेन दधि विधीयते। वेदेन विहितः, वेदेन विहितं दधि प्रयोजनवत् दधि अनर्थं जनयति वा? न, अर्थत्वम् अपि वर्तते। वेदविहितः प्रयोजनवदर्थो धर्मः इति यत् धर्मस्य लक्षणमुक्तं तद् दध्नि आगच्छति। दधि अपि मीमांसकमते धर्मः एव। पश्यन्तु, नैयायिकानां मीमांसकानां च मते ईषद्भेदः वर्तते। विहितक्रियाजन्यः धर्मः इति नैयायिकाः वदन्ति, पुण्यम् इति तस्य अर्थः। विहितक्रिया एव अथवा वेदविहितं धर्मः
वेदविहितं प्रयोजनवत् अनर्थं यत् न जनयति तादृशं सर्वमपि धर्मः इति मीमांसकाः वदन्ति। सम्यक् मीमांसकानां मते दधि अपि धर्मः विहितत्वात् प्रयोजनवत्वात् अर्थत्वात् च। सम्यक् अवगम्यते। तर्हि दधि द्रष्टुं शक्यते खलु? दधि द्रष्टुं शक्यते न वा? तर्हि दधिरूपः धर्मः मया प्रत्यक्षीकृतः इति मीमांसकैर्वक्तुं शक्यते एव खलु? शक्यते वा? तर्हि एकं वचनम् अस्ति, धर्मस्तु अतीन्द्रियः सर्वेषां दार्शनिकानां मते। मीमांसकान् पृच्छन्तु, धर्मः द्रष्टुं शक्यते वा? न शक्यते इति वदन्ति। दधि द्रष्टुं शक्यते वा? शक्यते इति वदन्ति। दधि धर्मो न वा? दधि धर्मः। तर्हि भवान् गृहीतः मया। दधि धर्मोऽपि द्रष्टुं शक्यतेऽपि इति विपरीतं जातं खलु? सत्यं? न विपरीतं जातम्। श्रेयस्साधनता ह्येषां नित्यं वेदात् प्रतीयते तादृक्त्वेन च धर्मत्वं तस्मान्नेन्द्रियगोचरः इति भट्टपादानां वार्तिकं वर्तते। भोः दधि दधित्वेनैव द्रष्टुं शक्यते, धर्मत्वेन द्रष्टुं न शक्यते। दधि धर्मः इति वेदादेव अवगन्तव्यं, चक्षुषा न अवगन्तुं शक्यते। दधि द्रष्टुं शक्यते। कीदृशं ज्ञानं जायते? दधित्वप्रकारक दधि विशेषक ज्ञानं जायते। अस्माकं कीदृशं ज्ञानम् अपेक्षितं? धर्मत्वप्रकारक दधि विशेषक ज्ञानम् अपेक्षितम्। इदं ज्ञानं प्रत्यक्षेण भवति वा? नित्यं वेदात् प्रतीयते। सम्यक् अवगम्यते? प्रत्यक्षेण अनुमित्या वा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्मात् वेदस्य वेदता इति अस्ति खलु? प्रत्यक्षेणैव सर्वं ज्ञायते चेत् कथं? वेदस्य का अपेक्षा तर्हि? वेदः किमर्थः? लौकिकप्रमाणेन यः उपायः कार्यकारणभावः अवगन्तुं न शक्यते तादृशं कार्यकारणभावं बोधयति इति कृत्वा वेदस्य महत्त्वं। वेदे इलेक्ट्रिसिटी अस्ति इति कृत्वा न। केचन वदन्ति वेदे सर्वम् अस्ति। श्रुतं वा इदं? वेदे सर्वम् अस्ति। वेदे सर्वम् अस्ति इति कृत्वा वेदस्य महत्त्वं वा? मया तु इदमपि श्रुतम्, इदमपि वेदे अस्ति इति। इदं तु लौकिकं विज्ञानं पठित्वा एव इदम् अवगन्तुं शक्यते, अस्य प्रक्रिया अवगन्तुं शक्यते। तदर्थं वेदस्य अपेक्षा अस्ति वा? अवगम्यते वा? वेदः किमर्थः? यत् लौकिकप्रमाणेन अवगन्तुं न शक्यते तदर्थं खलु वेदः। तर्हि वेदस्य माहात्म्यं वक्तव्यं चेत् वेदे सर्वमस्ति इति माहात्म्यं भवति वा? यत् लौकिकप्रमाणेन ग्रहीतुं न शक्यते तदपि वेदः बोधयति इति कृत्वा माहात्म्यं भवति वा? किं भाति? वेदे सर्वमस्ति। सर्वं तु फिजिक्स् पुस्तके अपि अस्ति। इदानीं भोगवस्तूनाम् अपेक्षा अस्ति खलु? तत्सर्वं फिजिक्स् द्वारा एव प्राप्तुं शक्यते। वेदस्य का अपेक्षा? अवगम्यते वा? इयं कारिका सर्वैः ज्ञायते। प्रत्यक्षेण अनुमित्या वा यस्तूपायो न बुध्यते एनं विदन्ति वेदेन तस्माद्वेदस्य वेदता। किमुक्तं? वेदस्य वेदता कस्मात्? लौकिकप्रमाणेन यत् न अवगम्यते तत् वेदेन बोध्यते इति कृत्वा खलु तस्य माहात्म्यं। किन्तु आधुनिकाः किं वदन्ति? वेदे सर्वमस्ति अतः वेदो महान्। वेदः कुतो महान्? यत् लौकिकप्रमाणेन न अवगम्यते तत् वेदः बोधयति इति कृत्वा वेदः महान्। सम्यक् वा? तर्हि अलौकिकः एकः कार्यकारणभावः वेदेन बोधितः। कः? यागः स्वर्गसाधनम्। यागस्वर्गसाधनम् इति यजेत स्वर्गकामः इति वाक्येन बोधितम्। किन्तु पूर्वोक्तरीत्या यागः कः? देवतोद्देशनं द्रव्यत्यागश्च इति क्रियाद्वयम्। देवतोद्देशनं नाम देवतावाचकपदस्य चतुर्थ्यन्तस्य उच्चारणम्। अग्नये, वायवे, प्रजापतये इति उच्चारणम् क्षणिकम् उच्चारणं जातम्। अनन्तरं सः शब्दो नश्यति। अग्रे किम्? इदं न मम इत्याकारिका मानसीक्रिया, सापि क्षणद्वयमेव तिष्ठति। तर्हि यागः क्षणिकः इति मीमांसकानां मतम्। सम्यक्? मीमांसकानाम् इत्युक्ते सर्वेषां यागः क्षणिको वर्तते।
तर्हि यागः क्षणद्वये समाप्यते। बृहन्न वर्तते। यागः क्षणद्वये समाप्यते। सम्यक् वा? स्वर्गो भवति वा? स्वर्गो न भवति। क्षणद्वयानन्तरं स्वर्गो भवति वा? तर्हि यागः स्वर्गस्य साधनम् इत्युक्ते प्रत्यक्षबाधः अस्ति। प्रत्यक्षेण बाधितं खलु। यागस्तु समाप्तः। इदानीम् एतादृशं यागं न स्वीकुर्वन्ति चेदपि दिनद्वयं यागश्चलति इति चिन्त्यतां लौकिकभाषया। बृहन्यागो वर्तते, 100 दिनानि यागः अनुष्ठीयते। अस्तु, किन्तु 100 दिनानन्तरं स्वर्गो भवति वा? न भवति। भवति वा? किञ्च यदि यागं कृत्वा झटिति स्वर्गः स्यात्, कोऽपि यागं न करोति। यतोहि मरणं भवेत् खलु। इदानीं मया यागः कृतः, स्वर्गप्राप्त्यर्थं यागः कर्तव्यः, किन्तु तत्र इच्छा कुतः? अग्रिमे जन्मनि स्वर्गो भविष्यति इति इच्छया यागः। इदानीमेव भविष्यति इत्युक्ते तत्प्राक् मरणं भवेत्। कोऽपि यागं न कुर्यात्। सम्यक् वा? तर्हि क्षणिकस्य यागस्य स्वर्गसाधनत्वं नास्ति। प्रत्यक्षेण बाधितम्। अनुपपन्नं। किम् अनुपपन्नं? यागस्य स्वर्गसाधनत्वम् अनुपपन्नं। सम्यक् खलु? वेदेन बोधितं यागस्वर्गसाधनं, किन्तु तत्र प्रत्यक्षादिप्रमाणेन बाधः, विरोधो वर्तते खलु। तर्हि यागस्य स्वर्गसाधनत्वम् अनुपपन्नं। किं किम् अनुपपन्नम् इति लिस्ट् कुर्वन्तु। दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम् अनुपपन्नम्। सम्यक्? यागस्य स्वर्गसाधनत्वम् अनुपपन्नम्। सम्यक्? तृतीयं स्थलं पश्यामः। पुरतः इदं रजतम् इति दृश्यते। पुरोवर्तिनि पदार्थे इदं रजतम् इत्याकारकं ज्ञानं मम उत्पन्नम्। सत्यत्वेन प्रतिपन्नस्य रजतस्य क्षणद्वयानन्तरं तत्र गत्वा पश्यामि, नेदं रजतम् इति ज्ञानं भवति। सम्यक् वा? वस्तुतः शुक्तिका वर्तते, किन्तु दोषवशात् मम कीदृशं ज्ञानम् उत्पन्नम्? इदं रजतम् अस्ति, इदं रजतम् इति भ्रमात्मकं ज्ञानम् उत्पन्नम्। समीपं गत्वा पश्यामि, नेदं रजतम् इति ज्ञानम् उत्पद्यते। सम्यक्? तर्हि प्रतीतस्य रजतस्य नेदं रजतम् इति निषेधः कर्तुं शक्यते वा? इदानीमेव प्रतिपन्नम्, इदानीमेव नास्ति इति वक्तुं शक्यते वा? अधुना क्षणद्वयात् प्राक् मया खलु दृष्टं रजतं। तर्हि रजतं प्रतीतं, प्रतीतस्य रजतस्य निषेधः कर्तुं शक्यते वा? प्रतीतस्य अस्य निषेधः कर्तुं शक्यते वा? तर्हि प्रतीतस्य रजतस्य कथं निषेधः कर्तुं शक्यते? प्रतीतस्य पुरोवर्तिनि प्रतीतस्य, पश्यतु, पुरोवर्तिनि प्रतीतं रजतम्, अन्यत्र रजतं नास्ति इति वक्तुं शक्यते, किन्तु यत्र प्रतीतं तत्रैव नास्ति इति वक्तुं शक्यते वा? अत्र मम माइक् दृश्यते, अत्र इव माइक् नास्ति इति वक्तुं शक्यते वा? यत्र रजतं प्रतीतं तत्रैव रजतं नास्ति इति वक्तुं शक्यते वा? अन्यत्र नास्ति इति वक्तुं शक्यते। अत्र माइक् अस्ति, अत्र माइक् नास्ति इति वक्तुं शक्यते। अत्र माइक् अस्ति, द्वितीयक्षणे अत्र माइक् नास्ति। इदम् उचितं भवति वा? यत्र प्रतीतं तत्रैव निषिध्यमानत्वम् अनुपपन्नमेव। न भवति। व्यधिकरणधर्मावच्छिन्नं किम्? सम्यक् मन्दं मन्दम् उच्चैः वदतु, यथा मया अवगम्येत तथा। भो, तत्सर्वम् इदानीं सिद्धं वा? कश्चित् पामरः मार्गे गच्छन् पुरोवर्तिनि शुक्तिका, पुरोवर्तिपदार्थे शुक्तिकायाम् इदं रजतम् इत्याकारकज्ञानवान्। सम्यक्? सः शास्त्रं जानाति वा? शास्त्रं न जानाति। कश्चित् सामान्यः मार्गे गच्छन्नस्ति, अयं सर्पः इति तस्य भ्रमो जातः, किन्तु सः धीरः, इतोपि स्टेप् द्वयम् अग्रे गतवान्। नायं सर्पः इति
स एव चिन्तयति इदम् उचितं वा इति चिन्तयन्तु। प्रक्रिया अनन्तरं का तत्र प्रक्रिया, सर्पः किमर्थं दृष्टः, दोषः आसीन्न वा इति अन्यत्। किन्तु अधुना मया अयं सर्पः इति ज्ञायते, क्षणद्वयानन्तरं यत्र सर्पप्रतीतिरासीत् तत्रैव सर्पस्य निषेधः मया क्रियते, इदं युक्तं वा? अत्र ग्लास् दृश्यते, क्षणद्वयानन्तरम् अहम् अत्र ग्लास् नास्ति, इदं सम्यक् वा? प्रतीतस्य रजतस्य अन्यत्र निषेधः उपपद्यते। अत्र प्रतीतम् अन्यत्र निषिद्धम् इत्युक्ते कोऽपि क्लेशो नास्ति। अत्र प्रतीतं नाम अस्मिन् प्रकोष्ठे रजतं वर्तते, मम प्रकोष्ठे रजतं नास्ति इत्युक्ते सम्यक्, कोऽपि क्लेशो नास्ति। अत्र रजतम् अस्ति, अत्रैव रजतं नास्ति इति विरुद्धं वाक्यं खलु? प्रतीतिरपि विरुद्धा। प्रतीतस्य यत्र रजतं प्रतीतं तत्रैव तस्य निषेधः उपपद्यते वा? अनुपपन्नं तत्। यत्र रजतं प्रतीयते तत्रैव रजतस्य निषिध्यमानत्वम् अनुपपन्नम्। अवगम्यते वा? भवन्तः वदन्ति वा उपपद्यते इति? यत्र प्रतीतं तत्रैव तस्य निषेधः कर्तुं शक्यते वा? तर्हि अस्य क्रियताम्। प्रतीयते खलु, अत्र मोबैल् अस्ति, प्रतीतम्, अनन्तरम् अत्रैव निषेधः कर्तुं शक्यते वा? आलोचयन्तु। अत्रैव मोबैल् नास्ति इति वक्तुं शक्यते वा? रजतस्थले कुतः शक्यते तर्हि? न शक्यते, अनुपपन्नमेव तत्। पुरोवर्तिनि प्रतीतस्य रजतस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नम्। अवगम्यते वा? अवगतम्? अन्यदेकं स्थलं पश्यामः। इदानीं किं स्थलं जातम् इदं? तृतीयं स्थलं खलु। दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम् अनुपपन्नम्। क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नम्। क्षणिकयागस्य इति उच्यते खलु। क्षणिकस्य यागस्य विशेषणं किं, विशेष्यं किं? क्षणिको यागः, क्षणिकः यागः। क्षणिकः कः? सः विशेषणं वा? यागः क्षणिकः, विशेषणं किं, विशेष्यं किं तदुच्यताम्। यागः विशेष्यः, विशेषणं किं? सः यागः खलु। सुन्दरः रामः, विशेषणं किं, विशेष्यं किं? सुन्दरः रामः खलु। सुन्दरः रामः खलु, सः विशेष्यं खलु। विशेषणं किमिति प्रश्नः भो। विशेष्यम् अवगतं, रामः। विशेषणं किं? विशेषणम् इत्युक्ते रामे विद्यमानो धर्मः। सुन्दरत्वं विशेषणं भोः तत्र। सुन्दरः न विशेषणं। सुन्दरः रामः, विशेषणं किं? सौन्दर्यं। सम्यक्। किन्तु अस्माभिः बालपाठनावसरे इदमेव श्रुतं। सुन्दरः इति विशेषणं, रामः इति विशेष्यं। तस्य कोऽर्थः? विशेषणवाचकपदम् इत्यर्थः। सुन्दरः इति विशेषणवाचकं पदम्। अवगतं वा? न विशेषणं। विशेषणम् इत्युक्ते विशेष्ये वर्तमानो धर्मः। क्वालिटी इति खलु, एड्जेक्टिव् इति इंग्लिश् मध्ये वदन्ति। कुत्र अस्ति तद्? विशेष्ये वर्तमानो धर्मः विशेषणं। सुन्दरः रामे वर्तते वा? सुन्दरत्वं रामे वर्तते वा? सुन्दरः रामः एव, तन्न विशेषणं। सौन्दर्यं, सुन्दरत्वम् इति विशेषणं। सम्यक्। तद्वदेव क्षणिकः यागः, क्षणिकत्वं विशेषणं। यागे क्षणिकत्वम् इति धर्मः वर्तते। यागः विशेष्यं, क्षणिकत्वं विशेषणं। सम्यक्। अत्र एकं वदामि, हेतुगर्भविशेषणम् इदम्। क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नम् इति यदि अहं वदामि, तर्हि क्षणिकत्वम् इति यागस्य विशेषणमस्ति खलु, तत् हेतुगर्भविशेषणम्। इदं पदम् अग्रे प्रौढग्रन्थेषु बहुवारम् आयाति। हेतुगर्भविशेषणम्। अर्थः ज्ञातुं शक्यते वा? हेतुगर्भविशेषणम्। धनवान् सुखी
धनवान् देवदत्तः सुखी इति एकं वाक्यं। धनवान् देवदत्तः सुखी। सम्यक् देवदत्तः सुखी वर्तते। कुतः? धनवत्वात्। धनम् अस्ति इति कृत्वा तस्य सुखं वर्तते इति। तर्हि धनवत्वम् इति विशेषणं कीदृशं? हेतुं समर्पयति। अवगतं वा? धनवत्वम् अथवा धनं देवदत्तस्य विशेषणं। तद्विशेषणं किं करोति? देवदत्तस्य सुखं प्रति धनं विशेषणम्। अतः हेतुं गर्भे स्थापयति इति कृत्वा हेतुगर्भविशेषणम्। सम्यक्। तर्हि यागः स्वर्गसाधनम् इत्यत्र कापि अनुपपत्तिर्नास्ति। क्षणिको यागः स्वर्गसाधनम् इत्युक्ते अनुपपत्तिरस्ति खलु? यागः क्षणिकः, स्वर्गस्तु बहु कालानन्तरं खलु लभ्यते। अतः क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नं। यागः यदि स्वर्गपर्यन्तम् अनुवर्तते तर्हि कापि अनुपपत्तिर्नास्ति। अनुपपत्तेः कारणं किं? यागस्य क्षणिकत्वं। यतः यागः क्षणिकः अतः तस्य क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नम्। सम्यक्। द्वितीया अनुपपत्तिः। तृतीया का? पुरोवर्तिनि प्रतीतस्य रजतस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नम्। पश्यन्तु सम्यक् श्रद्धया। अन्यत्र निषिध्यमानत्वं न अनुपपन्नम्। अन्यत्र निषेधः कर्तुं शक्यते एव। यत्र प्रतीतं तत्रैव निषेधः अनुपपन्नः। सम्यक्। अन्यदेकम् उदाहरणं पश्यामो वा? देवदत्तो वर्तते, तस्य जातकं मम निकटे वर्तते। जातकं कुण्डली। अत्र किं पदं प्रयुज्यते? जन्मकुण्डली इति खलु? मम एकं मित्रं महान् दैवज्ञः अस्ति। अहं देवदत्तस्य जातकं दर्शितवान्। सः उक्तवान् अयम् अत्यन्तं दीर्घायुः वर्तते, 100 वर्षाणि जीवति, शतायुर्वर्तते, इदानीमपि जीवति इति अवगतं मया। सम्यक्। अहं देवदत्तस्य गृहं गतवान्। सः तत्र नास्ति। देवदत्तः गृहे नास्ति। जीवी देवदत्तः गृहे नास्ति। कथं? जीवति इति मया प्रमाणेन एव अवगतम्। कुण्डल्यादिकं दृष्ट्वा सप्रमाणं मया अवगम्यते देवदत्तः जीवति, किन्तु तस्य गृहं गतवान्, सः गृहे नास्ति। भो बहिरस्ति इति एतावता निश्चितं वा? प्रमाणेन किम् अवगतमस्ति? देवदत्तः जीवति इति प्रमाणेन अवगतम्। सः गृहे नास्ति इत्यपि प्रमाणेन अवगतम्। इदानीं प्रमाणद्वये विरोधः अस्ति खलु? जीवति इति एकेन प्रमाणेन बोधितं, गृहे नास्ति इति अन्येन प्रमाणेन बोधितं। प्रमाणयोर्विरोधः अस्ति खलु? पश्यन्तु, सर्वत्रापि यत्र यत्र अनुपपत्तिरुक्ता सर्वत्रापि प्रमाणयोर्विरोधः अस्ति। यागः स्वर्गसाधनम् इति वेदप्रमाणेन बोधितं, यागः क्षणिकः इत्यपि अस्माभिः प्रकारान्तरेण अवगतं। सम्यक्। तर्हि प्रमाणद्वये विरोधः अस्ति खलु? क्षणिकस्य यागस्य कथं स्वर्गसाधनत्वम्? इदं रजतम् इति प्रमाणेन अवगतं खलु? इदं रजतम् इति प्रमाणेन अवगतं खलु? चक्षुरादिना। नेदं रजतम् इति कथम् अवगतं? तदपि प्रमाणेन अवगतं। तर्हि प्रमाणयोर्विरोधः अस्ति खलु? एकं प्रमाणं बोधयति इदं रजतम्, एकं प्रमाणं बोधयति नेदं रजतम्। तर्हि प्रमाणयोर्विरोधः अस्ति खलु? सम्यक्। प्रथमे स्थलेपि अस्ति। प्रथमं स्थलं किम्? सः दिवा भोजनं न करोति, प्रमाणेन अवगतं। सः पीनो वर्तते इत्यपि प्रमाणेन अवगतं। तर्हि अभुञ्जानस्य पीनत्वं कथं? प्रमाणविरोधः अस्ति खलु? भोजनं न करोति, दिवाकाले भोजनं न करोति इति प्रमाणेन अवगतं। पीनश्च वर्तते इत्यपि प्रत्यक्षादिप्रमाणेन अवगतं। तर्हि द्वयोः प्रमाणयोर्विरोधः आयाति सर्वेषु स्थलेषु। सः देवदत्तो जीवति इति मया प्रमाणेन अवगतं, सः अत्र नास्ति इत्यपि अवगतं। तर्हि प्रमाणयोर्विरोधः अस्ति खलु? अनुपपत्तिरस्ति। का अनुपपत्तिः? जीविनो देवदत्तस्य गृहासत्वम् अनुपपन्नम्। जीविनः देवदत्तस्य गृहासत्वम् अनुपपन्नम्। सम्यक् वा? चतुर्थं स्थलं जातं वा? इतोप्येकं स्थलं पश्यामः वा? इदं स्थलं ज्येष्ठानां परिचितं। तरति शोकमात्मवित्।
तरति शोकम् आत्मवित् इति छान्दोग्यश्रुतिः वर्तते। आत्मवित् शोकं तरति, आत्मज्ञानवान् शोकनिवृत्तिमान् इति अर्थः। यस्य आत्मज्ञानं वर्तते तस्य शोकः निवर्तते। सम्यक्। तर्हि आत्मज्ञानं शोकनिवृत्तिसाधनम्। यस्य आत्मज्ञानं वर्तते तस्य शोकः निवर्तते। तर्हि आत्मज्ञानं शोकनिवृत्तेः साधनं। शोकः इति बन्धस्य सर्वस्याप्युपलक्षणं प्रतिनिधिः। सम्यक्। शोकः इत्युक्ते बन्धः। घटपटादि जडप्रपञ्चः सर्वोऽपि बन्धकोटौ अन्तर्भवति संसारः इति। संसारो निवर्तते। शोकः निवर्तते इत्युक्ते संसारो निवर्तते। कः नियमः तत्र? उद्देश्यतावच्छेदकविधेययोः प्रयोज्यप्रयोजकभावः इति नियमं स्मरन्तु। उद्देश्यतावच्छेदकविधेययोः असतिवाधके प्रयोज्यप्रयोजकभावो भवति। अत्र किमुद्दिश्य किं विधीयते? सर्वत्रापि शास्त्रं यदा चिन्त्यते तदानीम् उद्देश्यविधेयभावः सम्यक् ज्ञातव्यः। तरति शोकम् आत्मवित् इत्यत्र किम् उद्दिश्य किं विधीयते तदुच्यताम्। आत्मज्ञानिनम् उद्दिश्य आत्मवित् शोकं तरति इति खलु। आत्मवित् इत्युक्ते आत्मज्ञानी, आत्मज्ञानवान्। आत्मज्ञानिनम् उद्दिश्य शोकतरणं विधीयते। शोकतरणं नाम बन्धनिवृत्तिः। सम्यक्। आत्मज्ञानिनम् उद्दिश्य शोकनिवृत्तिर्विधीयते। स्पष्टं वा? स्पष्टमस्ति। आत्मज्ञानिनम् उद्दिश्य इति यदा अहं वदामि तर्हि उद्देश्यं किम्? उद्देश्यः कः? आत्मज्ञानी। सम्यक्। आत्मज्ञानवान् उद्देश्यः। विधेयं किं? शोकतरणं, बन्धनिवृत्तिः विधेया। सम्यक्। उद्देश्यः आत्मज्ञानवान्, उद्देश्यता तस्मिन् आत्मज्ञानवति पुरुषे। उद्देश्यतावच्छेदकम् आत्मज्ञानम्। आत्मज्ञानवान् उद्देश्यः। उद्देश्यतावच्छेदकम् आत्मज्ञानवत्वम्। आत्मज्ञानवत्वम् इत्युक्ते आत्मज्ञानम् अथवा आत्मज्ञानी उद्देश्यः इति उच्यते चेत् उद्देश्यतावच्छेदकम् आत्मज्ञानित्वम्। आत्मज्ञानित्वम् इत्युक्ते आत्मज्ञानम् एव। तद्वत्वं तदेव इति नियमानुरोधेन। आत्मज्ञानवत्वम् इति वा उच्यताम्, आत्मज्ञानित्वम् इति वा उच्यताम्। आत्मज्ञानम् उद्देश्यतावच्छेदकम्। सम्यक्। विधेयं किम्? बन्धनिवृत्तिः। उद्देश्यतावच्छेदकम् आत्मज्ञानम्, विधेयं बन्धनिवृत्तिः। अस्माकं नियमः कः? उद्देश्यतावच्छेदकविधेययोः प्रयोज्यप्रयोजकभावः। तर्हि आत्मज्ञानं बन्धनिवृत्तेः प्रयोजकम्। आत्मज्ञानेन बन्धो निवर्तते। सम्यक् वा? अवगम्यते वा? अवगम्यते? तर्हि वाक्यस्य अर्थः कः? आत्मज्ञानं बन्धनिवृत्तिसाधनम्। यागः स्वर्गसाधनम् इतिवत् अत्रापि वाक्यार्थः आत्मज्ञानं बन्धनिवृत्तिसाधनम्। सम्यक्। इदमनुपपन्नम्। ज्ञानं तु अज्ञानस्यैव नाशकम्। ज्ञानमस्य नाशकं भवति वा? ज्ञानम् अज्ञानस्यैव नाशकम्। ज्ञानम् अस्य नाशकं न। ज्ञानं घटपटादिप्रपञ्चस्य नाशकमिति श्रुत्या उक्तं। कथं तत्? ज्ञानम् अज्ञानं निवर्तयति इत्युक्ते अनुपपत्तिर्नास्ति। पश्यन्तु। ज्ञानम् अज्ञानस्य निवर्तकम् इत्युक्ते अनुपपत्तिर्नास्ति। अनुपपत्तिः कदा अस्ति? ज्ञानं घटपटादिप्रपञ्चस्य निवर्तकम् इत्युक्ते अनुपपत्तिरस्ति। कुतः अनुपपत्तिरित्युक्ते ज्ञानम् अज्ञानस्यैव निवर्तकम्। प्रकाशेन तमः एव निवर्तते। प्रकाशेन तमः एव निवर्तते। प्रकाशेन इदं निवर्तते वा? चेर्। ययोर्विरोधः तदेव खलु निवर्तेत। ज्ञानाज्ञानयोः विरोधो वर्तते। प्रकाशतमसोर्विरोधो वर्तते। तमः प्रकाशयोर्विरोधो वर्तते। अतः तमसा प्रकाशो निवर्तते, प्रकाशेन तमः निवर्तते।
प्रकाशेन घटो निवर्तते इति दृष्टं वा कदापि? प्रत्युत प्रकाशेन घटो भासते, एतावत् पर्यन्तं न भासते स्म, इदानीं तु प्रकाशः आगतः इति कृत्वा घटो भासते। कोऽपि विरोधो नास्ति खलु? तर्हि ज्ञानस्य घटेन सह कः विरोधः? विरोधो नास्ति। तर्हि ज्ञानेन घटो निवर्तते इति उपपद्यते वा? ज्ञानेन अज्ञानं निवर्तते इति सम्यक्, ज्ञानेन प्रपञ्चो निवर्तते इति कथम्? किन्तु श्रुत्या उक्तं ज्ञानेन प्रपञ्चो निवर्तते। लौकिकप्रमाणेन अवगम्यते ज्ञानेन प्रपञ्चः कथं निवर्तयितुं शक्यते? अनुपपत्तिरस्ति, श्रुत्यर्थः अनुपपन्नः। ज्ञानेन प्रपञ्चनिवृत्तिरनुपपन्ना, दिवा भुञ्जानस्य पीनत्वम् अनुपपन्नम्, यागस्य स्वर्गसाधनत्वम् अनुपपन्नम्, जीविनो देवदत्तस्य गृहासत्वम् अनुपपन्नम्, अन्यत् किम् अनुपपन्नम्? पुरोवर्तिनि प्रतीयमानस्य रजतस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नम्। बहु अनुपपत्तिः वर्तते, बह्वी अनुपपत्तिः वर्तते, बह्व्यः अनुपपत्तयः सन्ति। सम्यक्? अस्तु, तर्हि सन्तु नाम अनुपपत्तयः। अनुपपत्तिरस्ति, अस्तु, अस्माकं का हानिः इति वक्तुं शक्यते वा? अनुपपत्तिरस्ति, प्रमाणयोर्विरोधः अस्ति चेत् किं कर्तव्यम्? परिहारार्थं यत्नः कर्तव्यः। कश्चित् न्यूनान् अङ्कान् प्राप्नोति, तेन किं कर्तव्यम्? अस्तु इति वक्तुं शक्यते वा? वक्तुं शक्येत, किन्तु सामान्यतया किं कर्तव्यम्? अधिकः प्रयासः कर्तव्यः खलु? तद्वत् अनुपपत्तिरस्ति, अस्तु नाम गच्छामः, कक्षां समापयामः इति न वक्तुं शक्यते। प्रमाणयोर्विरोधः प्रतीयते चेत् विरोधपरिहारार्थं यत्नः कर्तव्यः इति शास्त्रमर्यादा। सम्यक् वा? अनुपपत्तिरस्ति चेत् अनुपपत्तिवारणार्थं प्रयत्नः कर्तव्यः। अनुपपन्नं चेत् उपपादनीयम्। अनुपपन्नं चेत् उपपादनीयम्, उपपादनार्थं यत्नः कर्तव्यः। अनुपपत्तिः संरक्षणीया इति नास्ति। अनुपपत्तिः प्रतीयते चेत् अनुपपत्तिं वारयित्वा कथम् उपपादनं कर्तुं शक्यते इति यत्नः कर्तव्यः। सम्यक् वा? अवगम्यते? प्रथमा अनुपपत्तिः का आसीत्? पीनत्वम् अनुपपन्नम्। अत्र किञ्चित् श्रद्धया शृण्वन्तु। पीनत्वं, देवदत्तस्य पीनत्वम् अनुपपन्नम् इति नैव वदन्तु कदापि। देवदत्तस्य पीनत्वं भवितुम् अर्हति। पीनत्वस्य कारणम् अस्ति चेत् पीनत्वं भवति। देवदत्तस्य पीनत्वम् अनुपपन्नम् इति अशुद्धं वाक्यम्। दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम् अनुपपन्नम् इत्येव शुद्धं वाक्यम्। अतः यदा ग्रन्थं पश्यन्ति तदानीमपि तादृशपीनत्वम् इति पुनः पुनः आगच्छति। केवलं पीनत्वम् अनुपपन्नम् इति न, तादृशपीनत्वं, दिवा अभुञ्जाननिष्ठपीनत्वम् इति तस्य आशयः। तदेव अनुपपन्नमस्ति। देवदत्तः पीनो न भवितुमर्हति इति न। दिवा अभुञ्जानः कथं पीनो भवति इत्येव प्रश्नः। दिवा अभुञ्जानस्य पीनत्वम् अनुपपन्नम्। अनुपपन्नं चेत् किं क्रियताम्? उपपादनीयम्। अनुपपन्नं चेत् किं कर्तव्यम्? उपपादनीयम्। उपपादनीयं करणीयम्। उपपादनं करणीयम्। करणीयम् इति वक्तव्ये अन्यानि पदानि सन्ति वा? कर्तव्यं, कार्यं, करणीयं, सर्वेषाम् एकः एव अर्थः खलु? तद्वदेव उपपादनीयम् इति एतदर्थम् अन्यत् पदमस्ति वा? उपपाद्यम्। सम्यक् वा? दिवा अभुञ्जानस्य पीनत्वम् उपपाद्यम्। किञ्चित् उपपाद्यम् अस्ति चेत्, उपपादनीयम् अस्ति चेत् उपपादकम् अपि किञ्चित् भवेत् खलु? किञ्चित् उपपादनीयम् अस्ति चेत् उपपादकमपि किञ्चित् भवेत्। सम्यक्?
उपपादकं लभ्यते चेत् यत् अनुपपन्नत्वेन प्रतीयते स्म तत् उपपन्नं भविष्यति। सम्यक् वा? यत् अनुपपन्नत्वेन प्रतीयते तत् यदि अस्माभिः उपपादनीयं तर्हि किञ्चित् उपपादकं कल्पनीयम्। उपपादकं लभ्यते चेत् अनुपपन्नत्वेन यत् प्रतीयते स्म तदिदानीम् अनुपपन्नं न, तत् उपपन्नं भविष्यति। बहु कन्फ्यूस् जातं वा? उपपन्नम्, उपपादनीयम्, उपपादकं टङ्ग् ट्विस्टर् वत् जातम्। कानिचित् स्थलानि अस्माभिः दृष्टानि यत्र प्रमाणयोर्विरोधो वर्तते। प्रमाणयोर्विरोधः अस्ति चेत् विरोधपरिहारार्थं यत्नः कर्तव्यः। विरोधपरिहारार्थं किं कर्तव्यमित्युक्ते मध्ये किञ्चित् कल्पितं चेत्, मध्ये किञ्चित् उपपादकं कल्पितं चेत् विरोधः परिहर्तुं शक्यते। काचिदनुपपत्तिरस्ति तर्हि अनुपपत्तिपरिहारार्थं किमपि कल्पनीयम्। पश्यन्तु, कल्प्यते, कल्पयति, कल्पितम् इत्यादि प्रयोगाः यदा दर्शनग्रन्थेषु आयान्ति तदानीं कः अर्थः इति सम्यक् ज्ञातव्यम्। सामान्यतः सम्भाषणावसरे लोकभाषायां कल्प्यते, कविः कल्पयति इत्युक्ते इमेजिन् करोति इत्यर्थः। सम्यक्? व्यवहारावसरे, सम्भाषणावसरे कल्पयति, सः किमपि किमपि कल्पयति इत्युक्ते सः इमेजिन् करोति इत्यर्थः। किन्तु यदा प्रमाणानां विचारः प्रचलति तदानीं कल्प्यते इत्यस्य इमेजिन् क्रियते इति न अर्थः। प्रमाणेन कल्प्यते खलु? प्रमाणेन कल्प्यते इति इत्युक्ते यथार्थज्ञानं जायते इति। इमेजिनेशन् इत्युक्ते दिवास्वप्नवद् वर्तते। स्वप्नः सत्यो वा? तर्हि इमेजिनेशन् अपि कविना किमपि कल्पितं तत् सत्यं भवेत् इति नास्ति। किन्तु प्रमाणयोर्विरोधपरिहारार्थं मया किञ्चित् कल्पितम् इत्युक्ते तद् वस्तुतः वर्तते, प्रमाणेन कल्पितम् इत्यर्थः। कल्प्यते इति तत्र पारिभाषिकशब्दः, अर्थापत्तिप्रमाणेन ज्ञायते इति वक्तव्ये कल्प्यते इति पदप्रयोगः। कल्प्यते इत्यस्य इमेजिन् क्रियते इति न अर्थः, किन्तु अर्थापत्तिप्रमाणेन ज्ञायते इति एतावानेव अर्थः। सम्यक् अस्ति? अर्थः अवगन्तुं शक्यते? कोऽपि क्लेशो नास्ति। तर्हि पश्यन्तु, यत्र यत्र अस्माभिः अनुपपत्तिः प्रदर्शिता, यत्र यत्र प्रमाणयोर्विरोधो भवति इति अस्माकं भाति, तत्र किञ्चित् कल्पनं क्रियते चेत् विरोधः परिहर्तुं शक्यते। सम्यक्? इदानीं प्रथमा अनुपपत्तिः का आसीत्? दिवा अभुञ्जानस्य पीनत्वम् अनुपपन्नम्। अनुपपन्नं चेत् किं कर्तव्यम्? उपपादनीयम्। सम्यक्? उपपादनीयं। कथम् उपपादनीयं? तदर्थं किञ्चित् उपपादकं कल्पनीयम्। उपपादकं कल्प्यते चेत् अनुपपन्नत्वेन यत् ज्ञायते तदपि उपपन्नं भविष्यति। सम्यक्? उपपादकं किञ्चित् कल्प्यते चेत् यत् अनुपपन्नत्वेन प्रतीयते स्म तदिदानीम् उपपन्नं भविष्यति। उपपादनीयं खलु? तदर्थं किञ्चित् कल्पनीयम्। उपपाद्यं ज्ञायते चेत् उपपादकं कल्पयितुं शक्यते। किम् उपपाद्यं वर्तते? किम् उपपादनीयं वर्तते? दिवा अभुञ्जानस्य पीनत्वम् उपपादनीयं वर्तते, उपपाद्यं वर्तते। किं कल्प्यताम्? सः रात्रौ भोजनं करोति इति कल्प्यताम्। सम्यक्? रात्रौ भोजनं करोति चेत् इतः परं दिवा भोजनं न करोति तथापि पीनो वर्तते इति कापि अनुपपत्तिः अवशिष्यते वा? पीनत्वं तु दृश्यते, दिवा भोजनं न करोति इत्यपि दृश्यते। अस्माभिः किं चिन्तितं? दिवा अभुञ्जानस्य पीनत्वं कथम्? इदं तु अनुपपन्नं खलु? किन्तु यदि मया रात्रिभोजनम् उपपादकत्वेन कल्प्यते, उपपादकं
कस्य उपपादकं तादृशपीनत्वस्य उपपादकं रात्रिभोजनं तादृशपीनत्वस्य उपपादकं तन्मया कल्पितं चेत् उपपादकं कल्पितं चेत् पूर्वं यत् अनुपपन्नमिति भाति स्म तदिदानीम् उपपन्नं पीनत्वं तादृशपीनत्वं कथं रात्रौ भोजनं करोति इति कृत्वा पीनत्वं दिवा अभुञ्जानस्यापि पीनत्वं भवितुम् अर्हति यदि सः रात्रौ भोजनं करोति सम्यक् तर्हि रात्रिभोजनं कल्प्यते चेत् अनुपपत्तिः प्रमाणविरोधः प्रमाणयोर्विरोधः परिहर्तुं शक्यते सम्यक् अवगतम् एवमेव द्वितीयं स्थलं किमासीत् यागस्य स्वर्गसाधनत्वम् अनुपपन्नं खलु किमर्थं तत् तादृशपीनत्वम् इतिवत् क्षणिकस्य यागस्य अवगतं वा यागः यदि चिरकालस्थायी स्यात् तर्हि क्लेशो नास्ति क्लेशः कदा विरोधः कदा अनुपपत्तिः कदा यागस्य क्षणिकत्वे अनुपपत्तिर्वर्तते सम्यक् यागः यदि चिरकालस्थायी स्यात् तर्हि तस्य स्वर्गसाधनत्वं स्यात् तत्र अनुपपत्तिः कापि नास्ति यागस्य क्षणिकत्वं खलु अस्ति यागस्य क्षणिकत्वं कथम् इति मया निरूपितं यागपदार्थः ज्ञातव्यः सः सर्वोऽपि पदार्थः क्षणिकः एव वर्तते तर्हि क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नं किं क्रियताम् वेदस्य अप्रामाण्यं भवतु इति एकं स्वीकर्तुं शक्यते वा वेदस्य प्रामाण्यं रक्षणीयं खलु वेदेन बोधितं चेत् तस्य प्रामाण्यं रक्षणीयम् इति अस्माकं कर्तव्यं किं क्रियताम् याग स्वर्गयोर्मध्ये अपूर्वम् इति किञ्चित् स्वीक्रियताम् अवगतं वा यागजन्यं स्वर्गजनकं किञ्चित् व्यापाररूपेण अपूर्वं मध्ये कल्प्यते सम्यक् किम् अनुपपन्नमासीत् क्षणिकस्य यागस्य स्वर्गसाधनत्वम् अनुपपन्नं चेत् किं कर्तव्यम् उपपादनीयम् उपपाद्यं किम् उपपाद्यं यागस्य क्षणिकयागस्य स्वर्गसाधनत्वम् उपपाद्यं कथम् उपपाद्यम् उपपादकं किञ्चित् कल्पनीयं किं द्वयोः मध्यवर्ति अपूर्वं कल्प्यते चेत् अयं कार्यकारणभावः सम्यक् भवति क्षणिकस्य यागस्य अपूर्वद्वारा स्वर्गसाधनत्वम् इति मया उच्यते चेत् कापि अनुपपत्तिरस्ति वा अनुपपत्तिः परिहृता खलु कथं परिहृता मध्यवर्ति अपूर्वं कल्पितं सम्यक् तर्हि उपपादकं किम् अपूर्वम् उपपाद्यं किं यागस्य स्वर्गसाधनत्वं सम्यक् अस्ति विचारः अवगन्तुं शक्यते अग्रे किम् उदाहरणं पुरोवर्तिनः प्रतिपन्नस्य रजतस्य निषेधः कर्तुं न शक्यते कदा रजतं यदि सत्यं तर्हि निषेधः न कर्तुं शक्यते पुरोवर्तिनि प्रतिपन्नस्य रजतस्य तत्रैव निषिध्यमानत्वं कदा अनुपपन्नं रजतं यदि सत्यं तर्हि अनुपपन्नं तर्हि उपपादनीयं चेत् किं क्रियताम् रजतस्य सत्यत्वं नास्ति इति स्वीक्रियताम् अवगतं वा पुरोवर्तिनि प्रतिपन्नस्य रजतस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नं किन्तु कदा रजतं यदि सत्यं स्यात् तर्हि प्रतीतस्य तस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नं स्यात् किन्तु अनुपपन्नमित्युक्ते उपपादनीयमित्युक्ते किञ्चित् कल्पनीयम् उपपादकं कल्पनीयं किं कल्प्यते मया रजतस्य मिथ्यात्वं कल्प्यते मिथ्याभूतस्य रजतस्य प्रतीतस्य तत्रैव निषिध्यमानत्वम् उपपद्यते एव पश्यन्तु मिथ्याभूतं रजतम् इदं रजतमिति प्रतीयते समीपं गत्वा पश्यामि नेदं रजतमिति प्रतीयते अत्र कापि अनुपपत्तिरस्ति वा अनुपपत्तिः कदा सत्यं रजतं प्रतीयते तस्यैव तत्रैव निषिध्यमानत्वं चेत् अनुपपन्नम् अवगम्यते वा सम्यक् स्पष्टं खलु पुरोवर्तिनि प्रतीतस्य रजतस्य सत्यत्वं यदि स्वीक्रियते तर्हि तस्य तत्रैव निषिध्यमानत्वम् अनुपपन्नं भवति अनुपपत्तिपरिहारार्थम् उपपादकं कल्पनीयं खलु मया किं क्रियते सद्भिन्नं रजतं प्रतीयते इति उच्यते सत्यं रजतं प्रतीयते चेत् तस्य निषिध्यमानत्वम् अनुपपन्नमेव मिथ्यारजतं प्रतीयते चेत् क्लेशः नास्ति सम्यक् वा तर्हि पुरोवर्तिनि प्रतीतस्य रजतस्य तत्रैव निषिध्यमानत्वं रजतस्य सत्यत्वे अनुपपन्नं
इति कृत्वा मया रजतस्य मिथ्यात्वं स्वीक्रियते। मिथ्याभूतस्य रजतस्य तत्र निषिध्यमानत्वम् उपपद्यते एव। सम्यक् अस्ति वा? स्पष्टं खलु? मम विवक्षा अवगम्यते? पङ्क्तिम् अनन्तरं पठामः। इदानीम् अवगम्यते खलु? अग्रे किमस्ति उदाहरणम्? जीवति इति प्रमाणेन अवगतं, गृहे नास्ति इत्यपि अवगतं। प्रमाणयोर्विरोधः अस्ति, कथं परिहर्तव्यं? बहिरस्ति। बहिरस्ति इति केन प्रमाणेन अवगतम्? अर्थापत्तिप्रमाणेन। भवतां कः क्लेशः इत्युक्ते झटिति अर्थापत्तिप्रमाणेन सः बहिरस्ति इति कल्पितं खलु, अतः अनुपपत्तिरेव नास्ति इति भाति। किन्तु यावत्पर्यन्तम् एकेन प्रमाणेन सः जीवति इति उच्यते, अपरेण प्रमाणेन सः गृहे नास्ति इति उच्यते, तदानीम् अनुपपत्तिरस्ति। भवताम् अनुपपत्तिः कुतो न प्रतीयते इत्युक्ते भवन्तः झटिति कल्पयन्ति बहिरस्ति। सम्यक् वा? बहिरस्ति चेदेव जीविनः गृहासत्वम् उपपद्यते। सम्यक् वा? देवदत्तस्य बहिस्सत्वम् अङ्गीक्रियते चेदेव जीविनो देवदत्तस्य गृहासत्वम् उपपद्यते, अन्यथा अनुपपन्नमेव। अनुपपन्नं चेद् उपपादनीयम्। उपपादनीयं कथम् उपपादनीयं? सः बहिरस्ति इति कल्पनीयम्। देवदत्तस्य बहिस्सत्वं कल्प्यते चेत् जीविनस्तस्य गृहासत्वम् उपपद्यते, अन्यथा न उपपद्यते। सम्यक् वा? स्पष्टम्? अग्रे किम् उदाहरणम्? ज्ञानेन प्रपञ्चस्य निवृत्तिः अनुपपन्ना एव। ज्ञानम् अज्ञानस्य खलु नाशकम्, प्रपञ्चस्य नाशकं कथम्? प्रश्नः समीचीनः। उत्तरं किम्? ज्ञानेन प्रपञ्चो निवर्तते। भोः, ज्ञानेन अज्ञानं खलु निवर्तते। प्रपञ्चः कथं निवर्तेत इत्युक्ते किं कल्पनीयं? प्रपञ्चस्य उपादानम् अज्ञानम् इति स्वीक्रियते चेत् शक्यते। सम्यक् वा? ज्ञानेन प्रपञ्चस्य निवृत्तिः तदैव स्यात् यदि प्रपञ्चस्य उपादानम् अज्ञानं स्यात्, अन्यथा न। सत्यस्य प्रपञ्चस्य निवृत्तिर्ज्ञानेन न भवति। अवगम्यते खलु? श्रुत्या किमुक्तं? ब्रह्मज्ञानेन प्रपञ्चो निवर्तते। श्रुतेः प्रामाण्यं रक्षणीयं खलु? तर्हि किं कर्तव्यम्? ज्ञाननिवर्त्यत्वान्यथानुपपत्त्या प्रपञ्चस्य अज्ञानकल्पितत्वं स्वीकर्तव्यम्, अन्या गतिर्नास्ति। अवगम्यते? प्रपञ्चस्य ज्ञाननिवर्त्यत्वम् अन्यथा न उपपद्यते। अन्यथा इत्युक्ते यदि तस्य अज्ञानकल्पितत्वं न स्यात् तर्हि न उपपद्यते। अवगम्यते? जीविनो देवदत्तस्य गृहासत्वं कदा न उपपद्यते? बहिस्सत्वं विना न उपपद्यते। सम्यक्? पुरोवर्तिनः प्रतीयमानस्य रजतस्य तत्रैव निषिध्यमानत्वं रजतस्य सत्यत्वं स्वीक्रियते चेत् न उपपद्यते, अन्यथा न उपपद्यते। मिथ्यात्वं विना उपपत्तिर्नास्ति, मिथ्यात्वं स्वीक्रियते चेदेव उपपत्तिरस्ति। सम्यक् वा? अवगम्यते वा? अहं घोषं कृत्वा वदामि, तस्य प्रयोजनमस्ति वा? प्रयोजनं नास्ति खलु। मन्दं मन्दम् उच्यते चेदपि अवगन्तुं शक्यते। शक्यते खलु? न, मन्दं मन्दं वदामि चेत्, स्वीट् वाय्स् श्रूयते चेत् उत्तेजकं, निद्रायाः उत्तेजकं, सूर्यकान्तमणिरिव। अतः एवमेव वक्तव्यम्। अहम् आन्लैन् मध्ये यदा पाठयामि तदानीं पुरतः कोऽपि नास्ति, तथापि उच्चैरेव मम तद् जोश् आगच्छति। कोऽपि नास्ति पुरतः। मम पत्नी पृच्छति किमर्थम् उच्चैः उच्चैः घोषणं करोति इति। का अपेक्षा इत्युक्ते फीलिङ्ग् नागच्छति। फीलिङ्ग् अपेक्षितं खलु? किं फीलिङ्ग्? अहं पाठयन् अस्मि इति फीलिङ्ग् अपेक्षितं खलु? पुरतः जडः पदार्थो भवतु, क्लेशो नास्ति। फीलिङ्ग्, आहार्य आरोपः। अहं यद् वदामि तद् अवगच्छन्ति, तदर्थम् एवं वदामि। क्लेशः नास्ति खलु? केषाञ्चित् निद्राभङ्गो भवति, तदर्थमपि उच्चैः उच्चैः वक्तव्यम्। अग्रे किम् उदाहरणम् अवशिष्टम्? समाप्तं वा? एकमपि उदाहरणं न अवशिष्टं वा? एकं स्यात् खलु किमपि? तद् विशिष्टम् उदाहरणमस्ति। नाम भवन्तः सर्वं ज्ञात्वा आगताः, अहं वृथा पुनः घोषं कुर्वन्नस्मि अत्र।
द्वारं पिधेहि इति किञ्चित् वक्तव्यमस्ति तत्र। विश्वजिता यजेत इत्यपि तादृशमेव उदाहरणम्। अन्यत् किमपि अस्ति वा पश्यन्तु। पृथिव्याम् इतरभेदं कल्पयति इति खलु, तत्तु तत् अनुमानप्रमाणं पठित्वा पठनीयः अंशः अस्ति सः, अन्यथा नावगन्तुं शक्यते। व्यतिरेकिणः अनुमानत्वमेव व्यतिरेकिलिङ्गं नाङ्गीकृतमिति खलु। किं का जिज्ञासा? किं किं न साध्यते? देवदत्तस्य पीनत्वं प्रत्यक्षेण ज्ञायते, अनुमानं किमर्थम्? अनुमानेनैव खलु ज्ञातुं शक्यते इति दीपिकादौ अस्ति। नैयायिकैः एतादृशस्थले अनुमानप्रमाणम् अङ्गीकृतम् इति खलु। अर्थापत्तिप्रमाणं तु मीमांसकैरङ्गीकृतमस्ति, नैयायिकैः नाङ्गीकृतमस्ति। सम्यक् खलु। तर्हि नैयायिकैस्तु देवदत्तस्य रात्रिभोजनम् अनुमानप्रमाणेन ज्ञायते इति वक्तव्यम्। अनुमानप्रयोगः कीदृशः स्यात्? देवदत्तः रात्रिभोजनवान् दिवा अभुञ्जानत्वे सति पीनत्वात् इति खलु। अस्ति वा तर्कसङ्ग्रहपुस्तकमस्ति वा? अस्ति वा? तर्हि अहं सम्यक् उक्तवान् न वा इति इदानीं मया तु न दृष्टमस्ति। अस्ति, अनुमानमस्ति। कुत्र अन्विषन्तु इत्युक्ते आगमपरिच्छेदस्य दीपिकाभागः अस्ति खलु, तत्र अग्रे अर्थापत्तिः पृथक् प्रमाणं न इत्यादि निरूपणमस्ति दीपिकाभागे। तत्र पश्यन्तु, अनुमानम् एकम् उपन्यस्तमस्ति। अहं स्मरामि तत् सम्यक् अस्ति न वा इति न ज्ञायते, तथापि एवं स्यात्। देवदत्तः रात्रिभोजनवान् दिवा अभुञ्जानत्वे सति पीनत्वात्। सम्यक् खलु। अनुमानेन ज्ञातुं शक्यते इति भवतां भाति वा? सः रात्रिभोजनं करोति इति कल्प्यते इति किमर्थम्? अनुमीयते इति भवतु। अयम् अनुमानप्रयोगः समीचीनः खलु। कोऽपि क्लेशः अस्ति वा? देवदत्तः रात्रौ भोजनं करोति। कुतः? दिवा अभुञ्जानत्वे सति पीनत्वात्। सम्यक् अस्ति खलु। अहं पृच्छामि, व्याप्तिः कुत्र गृहीता? यत्र यत्र दिवा अभुञ्जानत्वे सति पीनत्वं तत्र तत्र रात्रिभोजनवत्वं। कुत्र? देवदत्ते इति न वक्तव्यम्। देवदत्ते साध्यं न सिद्धं, साधनीयं खलु। अन्यत्र कुत्र गृहीता? वदन्तु। यत्र यत्र धूमः तत्र तत्र वह्निः। व्याप्तिः कुत्र गृहीता? महानसे। तद्वदत्र दृष्टान्तमेकं वदन्तु। दृष्टान्तः अस्ति चेत् अस्तु, तत्र व्याप्तिः गृहीता, अत्र अनुमीयते। क्व दृष्टान्तः? अथवा देवदत्तसदृशः एकः पुरुषः प्रथमतः अन्वेष्टव्यः, यः दिवा भोजनं न करोति, पीनश्च वर्तते, रात्रौ भोजनं करोति, तस्मिन् व्याप्तिः गृहीता इति वक्तव्यम्। सम्यक् खलु। एवं कापि व्याप्तिरस्ति वा तद्वदन्तु आदौ। यत्र यत्र धूमः तत्र तत्र वह्निः इतिवत् यत्र यत्र दिवा अभुञ्जानत्वे सति पीनत्वं तत्र तत्र रात्रिभोजनवत्वम्। इदमस्ति वा? कुत्रचित् गृहीता वा इयं व्याप्तिः? न गृहीता खलु। गृहीता चेत् अन्या कथा, न गृहीता खलु। अत एव नैयायिकैस्तत्र व्यतिरेकि दृष्टान्तः उच्यते। भोः यन्नैवं तन्नैवम् इति। किमस्ति? मया यदा पृष्टं दीपिका पुस्तकम् अस्ति वा न वा इति, तदानीं सर्वे तूष्णीं तिष्ठन्ति स्म। ददातु। अस्तु, अस्तु, न ददातु, पठतु किमस्ति तत्र। तदन्यत् सम्भवः इति एकम् अन्यत् प्रमाणं पौराणिकैः स्वीक्रियते। 150 इति सम्भवप्रमाणेन अवगम्यते इति। तदस्तु, तदन्यत्। अर्थापत्तिप्रमाणं पृथगस्ति खलु इति ननु इत्यारभ्य प्रश्नः। नैयायिकैः समाधानमुक्तम्, अनुमानेन एव ज्ञातुं शक्यते, अतः अर्थापत्तेः पृथक् प्रमाणत्वं मास्तु। सम्यक् अनुमानप्रयोगः कः? देवदत्तः रात्रौ भुङ्क्ते,
दिवा अभुञ्जानत्वे सति पीनत्वात्। दृष्टान्तः न उक्तो वा? तदेव दृष्टान्तो नास्ति। दृष्टान्तः कः? कुत्र गृहीता व्याप्तिः? न गृहीता खलु? अतः तैः व्यतिरेकी दृष्टान्तः उच्यते। व्यतिरेकी दृष्टान्तः इत्युक्ते यत्र साध्यं नास्ति तत्र हेतुरपि नास्ति इति। यत्र यत्र वन्यभावः तत्र तत्र धूमाभावः इति। व्यतिरेकव्याप्तिर्गृहीता, किन्तु वेदान्तिनां मते व्यतिरेकव्याप्तिर् अनुमानस्य कारणं न। तदनुमानप्रकरणे पठनीयम्। किमस्ति? यन्नैवं तन्नैवम्। ओह तथा। नाम तैः एकः दृष्टान्तः सम्पादितः अस्ति। एकः बटुः पीनः वर्तते, दिने भोजनं न करोति, रात्रौ एव भोजनं करोति। तं दृष्टान्तीकृत्य देवदत्तोपि तथा इति अनुमीयते खलु? नाम अन्वयदृष्टान्तः एव उक्तः इति खलु? अन्वयदृष्टान्तः उक्तः खलु? तर्हि तस्य उत्तरं वक्तव्यं। कश्चित् लभ्यते मया व्याप्तिः गृहीता चेत् अनुमानेन साधयितुं शक्यते खलु इति इतः परं प्रश्नः। तत्रत्यां युक्तिं स्मरन्तु। येन तस्मिन् वटौ व्याप्तिः गृहीता सः अनुमानेन ज्ञातुं प्रभवेदपि, किन्तु भवद्भिः व्याप्तिः कुत्रापि गृहीता अस्ति वा? तथापि रात्रिभोजनं करोति इति अवगम्यते खलु? तर्हि केन प्रमाणेन इति उच्यताम्। व्याप्तिः गृहीता चेत् अनुमानप्रमाणेन देवदत्तः रात्रौ भुङ्क्ते इति अवगन्तुं शक्यते, किन्तु व्याप्तिग्रहणाभावेपि इदम् अवगन्तुं शक्यते खलु? केन प्रमाणेन? तर्हि तदर्थं पृथक् प्रमाणम् अङ्गीकर्तव्यम्। अवगम्यते वा? सम्यक् युक्तिं चिन्तयन्तु। कश्चित् व्याप्तिग्रहणस्थलविशेषः लभ्यते चेत् सम्यक्, तत्र मया इयं व्याप्तिः गृहीता। यत्र यत्र दिवा अभुञ्जानत्वे सति पीनत्वं तत्र तत्र रात्रिभोजनवत्वम् इति व्याप्तिः मया कुत्रचित् गृहीता चेत् सम्यक् मया अनुमानेन ज्ञातुं शक्यते। किन्तु यः एतादृशीं व्याप्तिं न जानाति सोऽपि सः रात्रौ भोजनं करोति इति कल्पयितुं शक्नोति खलु? किं प्रमाणम्? तर्हि तस्य यदि प्रमात्मकं ज्ञानं जायते तर्हि प्रमाणेन भवितव्यं खलु? तर्हि तस्य पुरुषस्य कृते वा अर्थापत्तिः पृथक् प्रमाणत्वेन अङ्गीकर्तव्या भविष्यति। अवगतं वा? अन्वयदृष्टान्तः लभ्यते चेत् सम्यक्, किन्तु भवतां लब्धः अस्ति वा कोऽपि वटुः यत्र भवद्भिः प्रत्यक्षेण व्याप्तिः गृहीता वर्तते, दिवा भोजनं न करोति? कोऽपि लभ्यते इति भाति? दिवा भोजनं न करोति, पीनश्च वर्तते। भो पीनः भवेत् भो, केवलं दिवा भोजनं न करोति इति पर्याप्तं नास्ति भो। कः हेतुः? दिवा अभुञ्जानत्वे सति पीनत्वात् इति खलु? विशिष्टः हेतुः वर्तते खलु? विशिष्टः पदार्थः अपेक्षितः। भो मया यदा पृष्टम् अन्वयदृष्टान्तो वा, तर्हि भवद्भिः उच्यते अन्वयदृष्टान्तः। भो इदम् अन्वयव्याप्तिरेव इयम्। अन्वयदृष्टान्तः एव अयम्। कथं स्वयं विपरीतं लिखन्ति भो? किरणावल्याम् अस्ति खलु? किरणावली इति कश्चित् नाम अस्माभिः सर्वैः सह एव ग्रन्थः दृश्यते, किन्तु साक्षात् विपरीतं लिखितम्। इदं सम्यक् नास्ति। किरणावली इति यः ग्रन्थः वर्तते, अन्वयव्याप्तिः दर्शिता, अनन्तरं व्यतिरेकव्याप्तिः इति उच्यते इत्युक्ते सम्यक् नास्ति इत्येव भाति। किन्तु मुक्तावल्यां स्पष्टमस्ति व्यतिरेकव्याप्तिरिति। एतैः अन्वयव्याप्तिः लिखिता इति मम आश्चर्यम्। अस्तु, अहं किं वदामि? किरणावली किञ्चित् जागरूकतया उपादेया। तस्य कारणमपि वदामि। मया इत्युक्ते साक्षात् मया दृष्टमिति न, केनचित् दर्शितमिति कृत्वा मया दृष्टं। तत्र तत्र लिखन्ति आत्मनः अणुत्वम् अङ्गीक्रियते वेदान्तिभिः, आत्मनः अणुत्वम् अङ्गीक्रियते वेदान्तिभिः। वेदान्तिभिः कुत्र आत्मनः अणुत्वम् अङ्गीकृतम्? अहं कक्षायाः अनन्तरं दर्शयामि। आत्मनः अणुत्वं वेदान्तिभिः अङ्गीक्रियते इति किरणावलीकाराः लिखन्ति। सम्यक्। तर्हि किम् अवगम्यते इत्युक्ते ते वेदान्तिनः न, माध्वाः वा स्युः, रामानुजीयाः वा स्युः, तैः आत्मनः अणुत्वम् अङ्गीक्रियते।
सम्यक् वा? अन्यैस्तु सर्वैः प्राचीनैः दार्शनिकैः आत्मनः विभुत्वमेव अङ्गीकृतमस्ति। सम्यक् वा? अतः किरणावली उपादेया किञ्चित् मनः उद्घाट्य जागरूकतया इदानीमेव पश्यतु कथं विपरीतं लिखितम्। अन्वयदृष्टान्तं दर्शयित्वा व्यतिरेकव्याप्त्या सिद्ध्यति इति उच्यते चेत् कथम्? सम्यक् वा? अहं यां युक्तिमुक्तवान् तां स्मरन्तु। अन्वयव्याप्तिर्वास्तु व्यतिरेकव्याप्तिर्वास्तु। यः व्याप्तिं जानाति तस्य अनुमानेन ज्ञातुं शक्यते इति सम्यक्। किन्तु भवन्तः न जानन्ति खलु। व्याप्तिम् अज्ञात्वापि सः रात्रौ भोजनं करोति इति तु प्रमातुं शक्यते एव। ज्ञायते न वा? व्याप्तिं ये न जानन्ति तेषामपि देवदत्तः रात्रौ भुङ्क्ते इति ज्ञानं भवति न वा? तर्हि तेषां कृते वा प्रमाणान्तरं कल्पनीयम् आपतति। सम्यक् सम्यक् जातं। द्वितीयं स्थलं किम्? किम्? इदमेकमेव स्थलं वा? ओ अन्यत् सर्वं जातं वा अस्माकं? ओ सर्वम् उपपादितं। तर्हि ग्रन्थं पठामो वा? अस्ति वा ग्रन्थः? इदानीम् अर्थापत्तिर्निरूप्यते। तत्र उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः। तत्र उपपाद्यज्ञानं करणम्, उपपादकज्ञानं फलम्। भो अहं पठन्नस्मि, सम्यक् पठामि न वा इति वदन्तु। इदानीम् अर्थापत्तिर्निरूप्यते। इदानीम् इत्युक्ते इदानीं न, आगमपरिच्छेदनिरूपणानन्तरम् अर्थापत्तिः निरूप्यते। तत्र उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः। तत्र उपपाद्यज्ञानं करणम्, उपपादकज्ञानं फलम्। येन विना यदनुपपन्नं तत् तत्र उपपाद्यम्। यस्याभावे यस्यानुपपत्तिः तत् तत्र उपपादकम्। यथा रात्रिभोजनेन विना दिवा अभुञ्जानस्य पीनत्वम् अनुपपन्नम् इति तादृशपीनत्वम् उपपाद्यम्। यथा वा रात्रिभोजनस्याभावे तादृशपीनत्वस्य अनुपपत्तिः इति रात्रिभोजनम् उपपादकम्। एवमेव अग्रे किम्? रात्रिभोजनकल्पनारूपायां प्रमितौ अर्थस्य आपत्तिः अर्थापत्तिः इति तत्पुरुषसमासेन अर्थापत्तिशब्दो वर्तते। कल्पनाकरणे पीनत्वादिज्ञाने तु अर्थस्य आपत्तिः यस्मात् इति बहुव्रीहिसमासेन अर्थापत्तिशब्दो वर्तते इति उभयोः तत्पदप्रयोगः। एवमस्ति खलु? अस्तु, इदानीं प्रथमतः समन्वयः। फलकरणयोः उभयोः तत्पदप्रयोगः। तर्हि अयम् अंशः मया न उक्तः, सः स्मर्तव्यः। कति प्रमाणानि अस्माकं मते? 6 प्रमाणानि। कानि तानि? व्याकरणदोषाः यैः कृताः तान् परिहृत्य वदन्ति वा? प्रत्यक्षम्, अनुमानम्, उपमानम्, आगमः, अर्थापत्तिः, अनुपलब्धिः चेति। अथवा समासः एव कर्तव्यः। सम्यक्। इमानि 6 प्रमाणानि। प्रमाः कति? प्रमाः 6 वा? किमर्थं डौट् किमर्थमस्ति? सर्वे एवं किमर्थं गभीराः? कति प्रमाः सन्ति इति ईज़ी क्वश्चन् खलु। 6 वा? न 6 प्रमाः न, 5 एव। अनुपलब्धिप्रमाणेन प्रत्यक्षप्रमा जायते। सम्यक् वा? तर्हि काः 5 प्रमाः? प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दबोधः, किम्? शाब्दबोधः। अग्रे अर्थापत्तिः। तर्हि किं जातं? प्रमाणस्यापि नाम अर्थापत्तिः, प्रमायाः अपि नाम अर्थापत्तिः। सम्यक्। तर्हि एकेन पदेन अर्थद्वयं बोधनीयं चेत् किं कर्तव्यम्?
प्रमाणपदेन प्रमा अपि बोधनीया प्रमाकरणम् अपि बोधनीयं चेत् किं कर्तव्यम्? व्युत्पत्तिः अन्यादृशी अपेक्षिता। प्रमीयते इति प्रमाणम् इति व्युत्पत्तिरुच्यते चेत् प्रमा इति तस्य अर्थः। सम्यक् अवगम्यते वा? प्रमीयते अनेन इति प्रमाणम् इति व्युत्पत्तिः प्रदर्श्यते चेत् प्रमाकरणम् इत्यर्थः। तद्वत् प्रकृतेऽपि अर्थापत्तिशब्दः प्रमां यदि बोधयेत् तर्हि अर्थस्य आपत्तिः अर्थापत्तिः इति तत्पुरुषसमासः स्वीकर्तव्यः। षष्ठी तत्पुरुषसमासेन अर्थापत्तिशब्दो वर्तते। सम्यक् यदि करणपरतया अर्थापत्तिशब्दः निष्पादनीयः तर्हि अर्थस्य आपत्तिः यस्मात् इति बहुव्रीहिसमासः स्वीकर्तव्यः। तर्हि फले करणे उभयोः अर्थापत्तिशब्दः व्युत्पत्तिभेदेन वर्तते। अवगम्यते वा? किमर्थं सा पङ्क्तिरागता अस्ति? अर्थापत्तिशब्देन प्रमा अपि बोध्यते, अर्थापत्तिशब्देन प्रमाणम् अपि बोध्यते। कथमित्युक्ते अर्थस्य आपत्तिः अर्थापत्तिः इति षष्ठी तत्पुरुषसमासः स्वीक्रियते चेत् अर्थापत्तिपदेन अर्थापत्तिप्रमा उच्यते। अर्थस्य आपत्तिः यस्मात् इति विग्रहः स्वीक्रियते चेत् अर्थापत्तिशब्देन अर्थापत्तिप्रमाणं बोध्यते। सम्यक् अस्ति? इदानीं प्रथमतः इदानीम् अर्थापत्तिः निरूप्यते। स्पष्टम्? तत्र उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः। सम्यक्? उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः। सम्यक्? तर्हि उपपाद्यज्ञानं प्रमाणम् उपपादकज्ञानं प्रमा। सम्यक् वा? इंद्रियं प्रमाणं ज्ञानम् इत्युक्ते प्रत्यक्षज्ञानं प्रमा। सम्यक्? व्याप्तिज्ञानं प्रमाणम् अनुमितिः प्रमा सादृश्यज्ञानं प्रमाणम् उपमितिः प्रमा पदज्ञानं प्रमाणं शाब्दबोधः प्रमा। तद्वत् प्रकृते उपपाद्यज्ञानेन उपपादककल्पनमिति खलु। तर्हि उपपाद्यज्ञानम् अर्थापत्तिप्रमाणम्। अर्थापत्तिप्रमाणं किम्? उपपाद्यज्ञानम्। अर्थापत्तिप्रमा का? तर्हि सम्यक् स्मरन्तु, उभयमपि ज्ञानमेव, करणमपि ज्ञानात्मकमेव, प्रमापि ज्ञानात्मिका एव। उपपाद्यज्ञानम् अर्थापत्तिप्रमाणम्, उपपादकज्ञानम् अर्थापत्तिप्रमा। सम्यक् अस्ति? अवगम्यते? अग्रे किमस्ति? इयं तु प्रतिज्ञा। तत्र उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः। इमम् अंशं स्मरन्तु। कल्पनम् इत्युक्ते इमेजिनेशन् इति न, प्रमाणेन ज्ञानमेव। किन्तु तत्र पारिभाषिकं पदमेकं स्वीकृतम्। अर्थापत्तिप्रमाणवादिभिः अर्थापत्तेः प्रामाण्यं यैरङ्गीक्रियते तैः किञ्चित् विलक्षणं पदं स्वीकर्तव्यं खलु। अनुमीयते, उपमीयते, प्रत्यक्षीक्रियते इत्यपेक्षया किञ्चित् विलक्षणं पदमपेक्षितं खलु। अतः कल्प्यते इति स्वीकृतं। तावता इमेजिन् क्रियते इति कविः यथा कल्पयति तथा इति न अर्थः। प्रमाणेन खलु कल्प्यते। सम्यक्? उपपाद्यज्ञानेन उपपादककल्पनम् अर्थापत्तिः प्रमा। कल्पनम् अर्थापत्तिः इत्युक्ते प्रमा। सम्यक्? अग्रे किम्? तर्हि इदानीम् उपपाद्यं नाम किम्? उपपादकं नाम किम् इति प्रत्येकं लक्षणम् उच्यते। किमस्ति? आदौ किं करणं किं फलम् इति उच्यते। तत्र उपपाद्यज्ञानं करणम् इत्युक्ते अर्थापत्तिप्रमाणम्, उपपादकज्ञानं फलम् इत्युक्ते अर्थापत्तिप्रमा। स्पष्टम्? अग्रे किम्? येन उपपाद्यं नाम किम् इति उच्यते। येन विना यत् अनुपपन्नं तत् तत्र उपपाद्यम्। सम्यक्? इदानीं सर्वेषु उदाहृतेषु स्थलेषु इदं योज्यते चेत् अस्माकं कार्यं सिद्ध्यति। येन विना यत् अनुपपन्नम्, आदौ इदं स्मरन्तु, यत् अनुपपन्नं तत् उपपाद्यम्। सम्यक् खलु? यत् अनुपपन्नं तत् खलु उपपादनीयम्।
सम्यक् वा? यत् अनुपपन्नं तत् उपपाद्यम्, येन उपपाद्यते तत् उपपादकम्। स्पष्टमस्ति? यत् अनुपपन्नं तत् उपपाद्यम्, येन उपपाद्यते तत् उपपादकम्। सम्यक् अस्ति? इदं मनसि निधाय पङ्क्तिद्वयस्यापि समन्वयः कर्तव्यः। अस्माकं स्थलेषु इदानीम् उपपाद्यं किम् उपपादकं किम् इति ज्ञातव्यम्। किम् अनुपपन्नं वर्तते प्रथमे स्थले? दिवाभुञ्जानस्य पीनत्वम्। तर्हि केवलं पीनत्वं नास्ति, तादृशपीनत्वं। तादृशपीनत्वम् इत्युक्ते रोगरहितस्य दिवा अभुञ्जानस्य देवदत्तस्य पीनत्वम्। इतः परं तादृशपीनत्वम् इत्येव व्यवहारः क्रियते। तादृशपीनत्वम् उपपाद्यम्। सम्यक्? द्वितीयं स्थलं किम्? क्षणिकस्य यागस्य स्वर्गसाधनत्वम् उपपाद्यम्। सम्यक्? तृतीयस्थले पुरोवर्तिनः रजतस्य तत्रैव निषिध्यमानत्वम् उपपाद्यम्। सम्यक्? अग्रे जीविनो देवदत्तस्य गृहासत्वम् उपपाद्यम्। सम्यक्? अन्यन्तरं प्रपञ्चस्य सत्यस्य प्रपञ्चस्य आत्मज्ञाननिवर्त्यत्वम् उपपाद्यम्। सम्यक् अस्ति? सम्यक्? इदानीं येन विना, रात्रिभोजनेन विना यत् तादृशपीनत्वम् अनुपपन्नं तत् तादृशपीनत्वं तत्र उपपाद्यं भवति। सम्यक्? अनन्तरं मध्यवर्त्यपूर्वं विना, येन विना इति सर्वत्र अन्वेतव्यं खलु। मध्यवर्त्यपूर्वं विना यत् क्षणिकयागस्य स्वर्गसाधनत्वम् अनुपपन्नं तत् क्षणिकयागगत स्वर्गसाधनत्वम् उपपाद्यम्। एवं रूपेण कुर्वन्ति वा? श्वः सर्वेषु स्थलेषु समन्वयं कृत्वा आगच्छन्ति वा? तर्हि अग्रिमं लैन् पठन्तु। यस्याभावे यस्य अनुपपत्तिः तत् तत्र उपपादकं। रात्रिभोजनस्य अभावे यस्य तादृशपीनत्वस्य अनुपपत्तिः तत् रात्रिभोजनं तत्र तादृशस्थले उपपादकम्। सम्यक् अस्ति? अस्माकं नेक्स्ट् उदाहरणे किम्? मध्यवर्त्यपूर्वस्य अभावे यस्य अनुपपत्तिः क्षणिकयागस्य स्वर्गसाधनत्व अनुपपत्तिः तत् मध्यवर्त्यपूर्वं तत्र उपपादकम्। सम्यक् अस्ति वा? अग्रे पङ्क्तिः कथम्? यस्याभावे यस्यानुपपत्तिः तत् तत्र उपपादकम्। अग्रे किम्? तदेव इदानीं लक्षणम् उक्त्वा उभयत्र समन्वयः प्रदर्श्यते। अग्रे न न न न न न तदेव लैन् द्वयम् अवशिष्टं खलु। यथा स्पष्टं? पङ्क्तिसमन्वयः अस्ति न वा? अग्रे कल्पनारूपायाम् इति अस्माकं पुस्तके। पङ्क्तिः अन्यथा अस्ति। तर्हि अहं यथा उक्तवान् तथा नास्ति वा? तर्हि कल्पनारूपायाम् इति नास्ति वा? तत्र किमस्ति? रात्रिभोजनकल्पनारूपायां प्रमितौ अर्थस्य आपत्तिः इति आपत्तिः कल्पना इति षष्ठी तत्पुरुष समासेन शब्दो वर्तते। अग्रे कल्पनाकरणपीनत्वादिज्ञाने तु इति खलु। कल्पनाकरणपीनत्वादिज्ञाने तु अर्थस्य आपत्तिः यस्मात् इति बहुव्रीहि समासेन अर्थापत्ति शब्दो वर्तते इति उभयोः फलतत्करणयोः अर्थापत्ति शब्दः वर्तते, प्रयोगः। सम्यक्? अग्रे किमस्ति? सा च अर्थापत्तिर्द्विविधा दृष्टार्थापत्तिश्रुतार्थापत्तिश्चेति तत् श्वः पश्यामः। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्।